ॐ श्रुतिस्मृतिपुराणानाम् आलयं करुणालयं नमामि भगवत्पादं शङ्करं लोकशङ्करं शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः। श्रीमद्भगवद्गीता शांकर भाष्यम तृतीयोऽध्यायः। शास्त्रस्य प्रवृत्ति विषयभूते द्वे बुद्धि भगवता निर्दिष्टे सांख्य बुद्धिः योग योगे बुद्धिः इति च। तत्र प्रजहाति यदा कामान् इत्यारभ्य आ अध्याय परिसमाप्तेः सांख्यबुद्ध्याश्रितानां सन्न्यासं कर्तव्यम् उक्त्वा तेषां तन्निष्ठतया एव च कृतार्थता उक्ता। एषा ब्राह्मी स्थितिः इति। अर्जुनाय च कर्मण्येवाधिकारस्ते मा ते संगोऽस्त्वकर्मणि इति कर्म एव कर्तव्यम् उक्तवान् योगबुद्धिम् आश्रित्य। न ततः एव श्रेयः प्राप्तिम् उक्तवान्। तत् एतद् आलक्ष्य पर्याकुलीकृतबुद्धिः अर्जुनः उवाच, कथं भक्ताय श्रेयोऽर्थिने यत् साक्षात् श्रेयः प्राप्तिसाधनं सांख्यबुद्धिनिष्ठां श्रावयित्वा मां कर्मणि दृष्टान् दृष्ट अनेकार्थ युक्ते पारंपर्येणापि अनैकान्तिकश्रेयः प्राप्तिफले नियुञ्जात् इति युक्तः पर्याकुलीभावः अर्जुनस्य। तदनुरूपश्च प्रश्नः जायसी चेत् इत्यादिः। प्रश्नापाकरणवाक्यं च भगवतः युक्तं यथा उक्तविभागविषये शास्त्रे। केचित्तु अर्जुनस्य प्रश्नार्थम् अन्यथा कल्पयित्वा तत्प्रतिकूलं भगवतः प्रतिवचनं वर्णयन्ति। यथा च आत्मना सम्बन्धग्रन्थे गीतार्थः निरूपितः तत्प्रतिकूलं च इह पुनः प्रश्नप्रतिवचनयोः अर्थं निरूपयन्ति। कथं? तत्र सम्बन्धग्रन्थे तावत् सर्वेषाम् आश्रमीणां ज्ञानकर्मणोः समुच्चयः गीताशास्त्रे निरूपितः अर्थः इति उक्तम्। पुनः विशेषितं च यावज्जीवश्रुतिचोदितानि कर्माणि परित्यज्य केवलात् एव ज्ञानात् मोक्षः प्राप्यते इति एतत् एकान्तेनैव प्रतिषिद्धम् इति। इह तु आश्रमविकल्पं दर्शयता यावज्जीवश्रुतिचोदितानाम् एव कर्मणां परित्यागः उक्तः। तत् कथम्? ईदृशं विरुद्धम् अर्थम् अर्जुनाय ब्रूयात् भगवान्। श्रोता वा कथं विरुद्धम् अर्थम् अवधारयेत्? तत्र एतत् स्यात् गृहस्थानाम् एव श्रौत कर्म परित्यागेन
केवलात् एव ज्ञानात् मोक्षः प्रतिषिध्यते न तु आश्रमान्तराणाम् इति। एतत् अपि पूर्वोत्तरविरुद्धमेव। कथम्? सर्वाश्रमीणां ज्ञानकर्मणोः समुच्चयः गीताशास्त्रे निश्चितः अर्थः इति प्रतिज्ञाय इह कथं तद्विरुद्धं केवलात् एव ज्ञानात् मोक्षं ब्रूयात् आश्रमान्तराणाम्। अथ मतं श्रौतकर्मापेक्षया एतद्वचनं केवलात् एव ज्ञानात् श्रौतकर्मरहितात् गृहस्थानां मोक्षः प्रतिषिध्यते इति। तत्र गृहस्थानां विद्यमानाम् अपि स्मार्तं कर्म अविद्यमानवत् उपेक्ष्य ज्ञानात् एव केवलात् इति उच्यते इति। एतदपि विरुद्धम्। कथम्? गृहस्थस्य एव स्मार्तकर्मणा समुचितात् ज्ञानात् मोक्षः प्रतिषिध्यते न तु आश्रमान्तराणाम् इति। कथं विवेकिभिः शक्यम् अवधारयितुम्? किंच यदि मोक्षसाधनत्वेन स्मार्तानि कर्माणि ऊर्ध्वरेतसां समुच्चीयन्ते तथा गृहस्थस्य अपि इष्यतां स्मार्तैः एव समुच्चयः न श्रौतैः। अथ श्रौतैः स्मार्तैः च गृहस्थस्य एव समुच्चयः मोक्षाय। ऊर्ध्वरेतसां तु स्मार्तकर्म मात्र समुचितात् ज्ञानात् मोक्षः इति। तत्र एवं सति गृहस्थस्य आयासबाहुल्यात् श्रौतं स्मार्तं च बहुदुःखरूपं कर्म शिरसि आरोपितं स्यात्। अथ गृहस्थस्य एव आयासबाहुल्य कारणात् मोक्षः स्यात् न आश्रमान्तराणां श्रौतनित्यकर्मरहितत्वात् इति। तत् अपि असत्। सर्वोपनिषत्सु इतिहासपुराणयोगशास्त्रेषु च ज्ञानाङ्गत्वेन मुमुक्षोः सर्वकर्मसन्न्यासविधानात् आश्रमविकल्पसमुच्चयविधानाच्च श्रुतिस्मृत्योः सिद्धः तर्हि सर्वाश्रमीणां ज्ञानकर्मणोः समुच्चयः न मुमुक्षोः सर्वकर्मसन्न्यासविधानात्। पुत्रैषणायाः वित्तैषणायाश्च लोकैषणायाश्च व्युत्थायाथ भिक्षाचर्यं चरन्ति। तस्मात् न्यासम् येषां तपसाम् अतिरिक्तम् आहुः न्यास एव इति अरेचयत् इति। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानुषुः इति च ब्रह्मचर्यात् एव प्रव्रजेत् इत्याद्याः श्रुतयः। त्यज धर्मम् अधर्मं च उभे सत्यानृते त्यज उभे सत्यानृते त्यक्त्वा येन त्यजसि तत्यज। संसारम् एव निस्सारं दृष्ट्वा सारदिदृक्षया प्रव्रजन्त्य कृतोद्वाहाः परं वैराग्यमाश्रिताः इति बृहस्पतिः। कर्मणा बध्यते जन्तुः विद्यया च विमुच्यते तस्मात् कर्म न कुर्वन्ति यतयः पारदर्शिनः इति शुकानुशासनम् इहापि च
सर्वकर्माणि मनसा सन्न्यस्य इत्यादि। मोक्षस्य च अकार्यत्वात् मुमुक्षोः कर्मानर्थक्यं नित्यानि प्रत्यवाय परिहारार्थानि इति चेत् न। असन्न्यासी विषयत्वात् प्रत्यवाय प्राप्तेः न हि अग्निकार्याद्यकरणात् सन्न्यासिनः प्रत्यवायः कल्पयितुं शक्यः। यथा ब्रह्मचारिणाम् असन्न्यासिनाम् अपि कर्मिणां न तावत् नित्यानां कर्मणाम् अभावात् एव भावरूपस्य प्रत्यवायस्य उत्पत्तिः कल्पयितुं शक्या। कथम् असतः सज्जायते इति असतः सज्जन्म संभव श्रुतेः यदि विहिताकरणात् असंभाव्यम् अपि प्रत्यवायं ब्रूयात् वेदः तदा अनर्थकरः वेदः अप्रमाणम् इति उक्तं स्यात्। विहितस्य करणाकरणयोः दुःखमात्रफलत्वात् तथा च कारकं शास्त्रं न ज्ञापकम् इति अनुपपन्नार्थं कल्पितं स्यात्। न च एतत् इष्टम्। तस्मात् न सन्न्यासिनां कर्माणि। अतः ज्ञानकर्मणोः समुच्चयानुपपत्तिः। जायसी चेत् कर्मणस्ते मता बुद्धिः इति अर्जुनस्य प्रश्नानुपपत्तेश्च यदि हि भगवता द्वितीये अध्याये ज्ञान कर्म च समुच्चित्य त्वया अनुष्ठेयम् इति उक्तं स्यात् ततः अर्जुनस्य प्रश्नः अनुपपन्नः। जायसी चेत् कर्मणः ते मता बुद्धिः इति अर्जुनाय चेत् बुद्धिकर्मणि त्वया अनुष्ठेय इति उक्ते या कर्मणो जायसी बुद्धिः सा अपि उक्ता एव इति। तत्किं कर्मणि घोरे मां नियोजयसि केशव इति उपालम् उपालम्भः प्रश्नः वा न कथञ्चन उपपद्यते। न च अर्जुनस्य एव जायसी बुद्धिः न अनुष्ठेया इति भगवता उक्तं पूर्वम् इति कल्पयितुं युक्तम्। येन जायसी चेत् इति विवेकतः प्रश्नः स्यात्। यदि पुनः एकस्य पुरुषस्य ज्ञानकर्मणोः विरोधात् युगपत् अनुष्ठानं न संभवति इति भिन्न पुरुष अनुष्ठेयत्वं भगवता पूर्वम् उक्तं स्यात्। ततः अयं प्रश्नः उपपन्नः जायसी चेत् इत्यादिः। अविवेकतः प्रश्नकल्पनायाम् अपि भिन्नपुरुषानुष्ठेयत्वेन ज्ञानकर्मनिष्ठयोः भगवतोः प्रतिवचनं नोपपद्यते। न च अज्ञाननिमित्तं भगवत्प्रतिवचनं कल्पनीयम्। अस्मात् च भिन्नपुरुषानुष्ठेयत्वेन ज्ञानकर्मनिष्ठयोः भगवतः प्रतिवचनदर्शनात् ज्ञानकर्मणोः समुच्चयानुपपत्तिः। तस्मात् केवलात् एव ज्ञानात् मोक्षः इति एषः अर्थः निश्चितः गीतासु सर्वोपनिषत्सु च। ज्ञानकर्मणोः एकं
वद निश्चित्य इति च एकविषया एव प्रार्थना अनुपपन्ना उभयोः समुच्चय संभवे कुरु कर्मैव तस्मात् त्वम् इति च ज्ञाननिष्ठा संभवम् अर्जुनस्य अवधारणेन दर्शयिष्यति। अर्जुन उवाच जायसी चेत् कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्मणि घोरे मां नियोजयसि केशव। हम्म। जायसी श्रेयसी चेत् यदि कर्मणः सकाशात् ते तव मता अभिप्रेता बुद्धिः जनार्दन यदि बुद्धिकर्मणि समुचिते इष्टे तदा एकं श्रेयः साधनम् इति कर्मणः जायसी बुद्धिः इति कर्मणः अतिरिक्तकरणं बुद्धेः अनुपपन्नम् अर्जुनेन कृतं स्यात् न हि तदेव तस्मात् फलतो फलतः अतिरिक्तं स्यात् तथा च कर्मणः श्रेयस्करी भगवतोक्ता बुद्धिः अश्रेयस्करं च कर्म कुर्वीति मा प्रतिपादयति तत्किं नु कारणम् इति भगवतः उपालम्भम् इव कुर्वन् तत्किं कस्मात् कर्मणि घोरे क्रूरे हिंसालक्षणे मां नियोजयसि केशव इति च यद् आह तच्च नोपपद्यते अथ स्मार्तेनैव कर्मणा समुच्चयः सर्वेषां भगवता उक्तः अर्जुनेन च अवधारितः अवधारितः चेत् तत्किं कर्मणि घोरे मां नियोजयसि इत्यादि कथं युक्तं वचनम् किंच व्यामिश्रेणेव वाक्येण बुद्धिं मोहयसीव मे तदेकं वद निश्चित्य येन श्रेयोऽहमाप्नुयाम्। व्यामिश्रेणेव यद्यपि विविक्ताभिधायी भगवान् तथापि मम मंदबुद्धेः व्यामिश्रम इव भगवत् वाक्यं प्रतिभाति तेन मम बुद्धिं मोहयसि इव मम बुद्धिव्यामोहापनय बुद्धिव्यामोहापनयाय हि प्रवृत्तः त्वं तु कथं मोहयसि अतः ब्रवीमि बुद्धिं मोहयसि इव मे मम इति त्वं तु भिन्नकर्तृकयोः ज्ञानकर्मणोः पुरुषानुष्ठानासंभवं यदि मन्यसे तत्र एवं सति तत्तयोः एकं बुद्धिं कर्मं वा इदमेव अर्जुनस्य योग्यं बुद्धिशक्त्यवस्थानुरूपम् इति निश्चित्य वद ब्रूहि येन ज्ञानेन कर्मणा वा अन्यतरेण श्रेयः अहम् आप्नुयाम् प्राप्नुयाम् इति यद् उक्तं तदपि नोपपद्यते यदि हि कर्मिष्ठायां गुणभूतम् अपि ज्ञानं भगवता उक्तं स्यात् तत् कथं तयोः एकं वद इति एकविषया एव अर्जुनस्य शुश्रूषा स्यात् न हि भगवता पूर्वम् उक्तम् अन्यतरत् एव ज्ञानकर्मणोः वक्ष्यामि नैव
द्वयम् इति येन उभयप्राप्ति असंभवम् आत्मनो आत्मनः मन्यमानः एकम् एव प्रार्थयेत् प्रश्नानुरूपम् एव प्रतिवचनं श्रीभगवानुवाच लोकेऽस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन साङ्ख्यानां कर्मयोगेन योगिनाम् लोके अस्मिन् शास्त्रार्थानुष्ठानादिकृतानां त्रैवर्णिकानां त्रिविधा द्विविधा द्विप्रकारा निष्ठा स्थितिः अनुष्ठेय तात्पर्यम् पुरा पूर्वं सर्गादौ प्रजाः सृष्ट्वा तासाम् अभ्युदय निःश्रेयस प्राप्तिसाधनं वेदार्थसम्पदा वेदार्थसम्प्रदायम् आविष्कुर्वता प्रोक्ता मया सर्वज्ञेन ईश्वरेण हे अनघ अपाप तत्र का सा द्विविधा निष्ठा इति आह तत्र ज्ञानयोगेन ज्ञानम् एव योगः तेन सांख्यानाम् आत्मानात्मविषय विवेक विज्ञानवताम् ब्रह्मचर्य आश्रमात् एव कृतसन्न्यासानां वेदांत विज्ञान सुनिश्चितार्थानां परमहंस परिव्राजकानां ब्रह्मणि एव अवस्थितानां निष्ठा प्रोक्ता कर्मयोगेन कर्म एव योगः कर्मयोगः तेन कर्मयोगेन योगिनां कर्मिणां निष्ठा प्रोक्ता इत्यर्थः यदि च एकेन पुरुषेण एकस्मै पुरुषार्थाय ज्ञानं कर्म च समुच्चित्य अनुष्ठेयं भगवता इष्टम् उक्तं वक्ष्यमाणं वा गीतासु वेदेषु चोक्तम् कथम इह अर्जुनाय उपसन्नाय प्रियाय विशिष्ट भिन्न पुरुष कर्तृके एव ज्ञानकर्मनिष्ठे ब्रूयात् यदि पुनः अर्जुनः ज्ञानं कर्म च द्वयं श्रुत्वा स्वयं एव अनुष्ठास्यति अन्येषां तु भिन्नपुरुषानुष्ठेयतां वक्ष्यामि इति मतं भगवतः कल्प्येत तदा रागद्वेषवान् अप्रमाणभूतः भगवान् कल्पितः स्यात् तच्च अयुक्तम् तस्मात् कयापि युक्त्या न समुच्चयः ज्ञानकर्मणोः यत् अर्जुनेन उक्तं कर्मणः जायस्त्वं बुद्धेः तच्च स्थितम् अनिराकरणात् तस्याश्च ज्ञाननिष्ठायाः सन्न्यासिनाम् एव अनुष्ठेयत्वं भिन्नपुरुषानुष्ठेयत्ववचनात् भगवतः एवमेव अनुमतिम् इति गम्यते मां च बन्धकारणे कर्मणि एव नियोजयसि इति विषण्ण मनसम् अर्जुनम् विषण्ण मनसम् अर्जुनम् कर्म न आरभे इति एवं मन्वानम् आलक्ष्य आह भगवान् न कर्मणामणारम्भात् इति अथवा ज्ञानकर्मनिष्ठयोः परस्परविरोधात् एकेन पुरुषेण युगपत् अनुष्ठातुम् अशक्यत्वे सति इतरेतर
अनपेक्षयोः एव पुरुषार्थहेतुत्वे प्राप्ते कर्मनिष्ठायाः कर्मनिष्ठायाः ज्ञाननिष्ठाप्राप्तिहेतुत्वेन पुरुषार्थहेतुत्वं न स्वातन्त्र्येण ज्ञाननिष्ठा तु कर्मनिष्ठोपायलब्धात्मिका सती स्वातन्त्र्येण पुरुषार्थहेतुः अन्यान् अपेक्षा इति एतम् अर्थं प्रदर्शयन् प्रदर्शयन् प्रदर्शयिष्यन् आह भगवान्। क्षम्यताम्। न कर्मणामनारम्भात् नैष्कर्म्यं पुरुषोऽश्नुते न च सन्न्यसनादेव सिद्धिं समधिगच्छति। न कर्मणां क्रियाणां यज्ञादिनाम् इह जन्मनि जन्मान्तरे वा अनुष्ठितानाम् उपात्तदुरितक्षयहेतुत्वेन सत्त्वशुद्धिकारणानां तत्कारणत्वेन च ज्ञानोत्पत्तिद्वारेण ज्ञाननिष्ठाहेतूनां ज्ञानम् उत्पद्यते पुंसां क्षयात् पापस्य कर्मणः यथा आदर्शतलप्रख्ये पश्यत्यात्मानमात्मनि इत्यादि स्मरणात् अनारंभात् अननुष्ठानात् नैष्कर्म्यं निष्कर्म भावं कर्मशून्यतां ज्ञानयोगेन निष्ठां निष्क्रियात्मस्वरूपेण एव अवस्थानम् इति यावत् पुरुषः न अश्नुते न प्राप्नोति इत्यर्थः। कर्मणामनारंभात् नैष्कर्म्यं न अश्नुते इति वचनात् तद् विपर्ययात् तेषाम् आरंभात् नैष्कर्म्यम् अश्नुते इति गम्यते। कस्मात् पुनः कारणात् कर्मणाम् अनारंभात् नैष्कर्म्यं न अश्नुते इति उच्यते। कर्मारंभस्य एव नैष्कर्म्योपायत्वात् न हि उपायम् अन्तरेण उपेय प्राप्तिः अस्ति। कर्मयोगोपायत्वं च नैष्कर्म्य लक्षणस्य ज्ञानयोगस्य श्रुतौ इह च प्रतिपादनात् श्रुतौ तावत् प्रकृतस्य आत्मलोकस्य वेद्यस्य वेदनोपायत्वेन तम एतं वेदानुवचनेन ब्राह्मणा विविदिषन्ति यज्ञेन इत्यादिना कर्मयोगस्य ज्ञानयोगोपायत्वं प्रतिपादितम्। इहापि च सन्न्यासस्तु महाबाहो दुःखमाप्तुमयो गतः योगिनः कर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये यज्ञोदानं तपश्चैव पावनानि मनीषिणाम् इत्यादि प्रतिपादयिष्यति। ननु च अभयं सर्वभूतेभ्यः दत्त्वा नैष्कर्म्यम् आचरेत् इत्यादौ कर्तव्यकर्मसन्न्यासात् अपि नैष्कर्म्यप्राप्तिं दर्शयति। लोके च कर्मणामनारम्भात् नैष्कर्म्यम् इति प्रसिद्धतरम्। अतः च नैष्कर्म्यार्थिनः किं कर्मारम्भेन इति प्राप्तम्। अतः आह न च सन्न्यसनात् एव इति। न अपि सन्न्यसनात् एव केवलात् कर्म परित्याग मात्रात् एव ज्ञानरहितात् सिद्धिं नैष्कर्म्य लक्षणां ज्ञानयोगेन निष्ठां समधिगच्छति न प्राप्नोति। कस्मात् पुनः कारणात् कर्म संन्यास मात्रात् एव केवलात् ज्ञानरहितात् सिद्धिं नैष्कर्म्य लक्षणां पुरुषः
न अधिगच्छति इति हेत्वाकांक्षायाम् आह। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्म कृत कार्यते ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः। न हि यस्मात् क्षणमपि कालं जातु कदाचित् कश्चित् तिष्ठति अकर्मकृत् सन्। कस्मात् कार्यते प्रवर्त्यते हि यस्मात् अवशः एव अस्वतन्त्र एव कर्म सर्व प्राणी प्रकृतिजैः प्रकृतितः जातैः सत्वरजस्तमोभिः गुणैः अज्ञः इति वाक्यशेषः। यतः वक्ष्यति गुणैः यः न विचाल्यते इति। सांख्यानां पृथक्करणात् अज्ञानम् एव हि कर्मयोगः न ज्ञानिनाम्। ज्ञानिनां तु गुणैः अचाल्यमानानां स्वतश्चलनाभावात् कर्मयोगः नोपपद्यते। तथा च व्याख्यातम् वेदाविनाशिनम् इत्यत्र। यत् तु अनात्म अनात्मज्ञः चोदितं कर्म नारभते इति तद् असद् एव इति आह। कर्मेन्द्रियाणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। कर्मेन्द्रियाणि हस्तादीनि संयम्य संहृत्य यः आस्ते तिष्ठति मनसा स्मरन् चिन्तयन् इन्द्रियार्थान् विषयान् विमूढात्मा विमूढान्तःकरणः मिथ्याचारः मृषाचारः पापाचारः सः उच्यते। यस्त्विन्द्रियाणि मनसा नियम्यारभतेऽर्जुन कर्मेन्द्रियैः कर्मयोगम् असक्तः स विशिष्यते। यः तु पुनः कर्मण्यधिकृतः अज्ञः बुद्धीन्द्रियाणि मनसा नियम्य आरभते। अर्जुनः कर्मेन्द्रियैः वाक्पाण्यादिभिः किम् आरभते इति आह। कर्मयोगेन असक्तः सन् फलाभिसन्धिवर्जितः सः विशिष्यते इतरस्मात् मिथ्याचारात्। यतः एवम् अतः नियतं कुरु कर्म त्वं कर्म ज्यायो ह्यकर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येद कर्मणः। नियतं नित्यं शास्त्रोपदिष्टं यः यस्मिन् कर्मणि अधिकृतः फलाय च अश्रुतं तत् नियतं कर्म तत्कुरु त्वं हे अर्जुन। यतः कर्म जायः अधिकतरं फलतः कि यस्मात् अकर्मणः अकरणात् अनारंभात्। कथं शरीरयात्रा शरीरस्थितिः अपि च ते तव न प्रसिद्धेत् प्रसिद्धिं न गच्छेत् अकर्मणः अकरणात्। अतः दृष्टः कर्माकर्मणोः विशेषः लोके यच्च मन्यसे बन्धनार्थत्वात् कर्म न कर्तव्यम् इति तद् अपि असत्। कथम् यज्ञार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्म बन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। यज्ञो वै विष्णुः इति श्रुतेः
यज्ञः ईश्वरः तदर्थं यत् क्रियते तत् यज्ञार्थं कर्म तस्मात् कर्मणः अन्यत्र अन्येन कर्मणा लोकः अयम् अधिकृतः कर्म कृत् कर्म बन्धनः कर्म बन्धनं यस्य सः अयं कर्म बन्धनः लोकः न तु यज्ञार्थात् अतः तदर्थं यज्ञार्थं कर्म कौन्तेय मुक्तसङ्गः कर्मफलसङ्गवर्जितः सन् समाचारः निवर्तय इतश्च अधिकृतेन कर्म कर्तव्यम् सह यज्ञाः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविष्यध्वम् एष वोस्त्विष्टकामधुक् सह यज्ञा यज्ञ सहिताः प्रजाः त्रयः वर्णाः ताः सृष्ट्वा उत्पाद्य पुरा पूर्वं सर्गादौ उवाच उक्तवान् प्रजापतिः प्रजानां स्रष्टा अनेन यज्ञेन प्रसविष्यध्वं प्रसवः वृद्धिम् उत्पत्तिः त्वं कुरुध्वम् एषः यज्ञः वः युष्माकम् अस्तु भवतु इष्टकामधुक् इष्टान् अभिप्रेतान् कामान् फलविशेषान् दोग्धी इति इष्टकामधुक् कथम् ॐ पूर्णमदः पूर्णमिदं पूर्णात् पूर्णमुदच्यते पूर्णस्य पूर्णमादाय पूर्णमेवावशिष्यते ॐ शान्ति शान्ति शान्तिः